ओम सत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्यकेन सवितारतेन देवो यादि भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम्मस्यैक्यस्य सुकृतम् एषामीशे पदपतिपदौनां चतुष्पदामदद्यवतां निष्क्रीदोऽयमज्ञियं भागमे दुराग्यस्फोषायजमानस्य चन्दो अग्निर्मूर्धादिवक्ककुपतिपतिव्या अयम् अपागं रेतागं सृजन्वसे स्योना पृथ्वी भवारुक्षरा निवेशनी यश्चानः सर्मसप्रताः क्षेत्रस्य वतिना वयगं हिदेनेव जयामसि कामस्वं भोषयिस्वासनो मृडाधिदृशे प्रवशुक्राय भानवे परत्तगम् अभ्यं मदिञ्जाग्नये सुपूतं यो देव्या निमानुषा जनूश्चन्दर्विश्वानि वित्पना जिगादि इन्द्राणी मासु नारीष सुपत्नीव मघवश्रवं नह्यश्चापरं जनजनसा मरते पतिः इन्द्रं भो विश्वतस्परिहवामहे जनेभ्यस्माकमस्तु केवलः आभ्यायश्च समेतु मे विश्वतः भवावाजस्य संगते अप्सु मे सोमो ब्रवीदन्दर्विश्वानि भेटजाग्निञ्च विश्वसम्भो मापस्य विश्वभेटजीः गौरीमिमाय सलिलानि दट्यद्धेकपदी द्विपदी साजरुपदी अट्ठापदी नवपदी बहुषी सहस्रा अक्षरा परमे व्योमन् उद्बुद्ध्य स्वाग्ने पतिजागृह्येन मट्टा पूर्ते सगं तेजामयञ्च पुनः स्थापितर्भ्यमानम्